अधिमंचम विराजमानाः विविध विद्यावदाताः विद्वांसः श्रीमन्तः अध्यक्ष महोदयाः मत् समक्षम विराजमानाः विविध विद्या पारदृश्यानः सम्मान्याः केंद्रीय संस्कृत विश्वविद्यालयस्य कुलपति महोदयाः अथ च सद्यः विश्व भारती पुरस्कारेण सभाजिताः मान्याः हरदत्त मिश्र महोदयाः अथ च विविध विद्यासु भूति परिश्रमाः विद्वांसः भवतां समक्षं पाणिनीयं प्रकृति प्रत्यय विज्ञानम् इत्यधिकृत्य किंचित ब्रवीमि। पाणिनिना ये शब्दाः अनुशासिताः सन्ति ते शब्दाः प्रकृति प्रत्यय विधिना तेन अनुशासिताः। अथ च तदनुशासनं विज्ञान रूपेण वक्तुं शक्यते अस्माभिः वक्तुं। विज्ञानस्य परिभाषा अस्ति सा परिभाषा पाणिनीयानुशासने सर्वथा वरीवर्ति सर्वथा उपादेया भवति। विज्ञानं नाम किं? विज्ञाने नियमः भवति, परिभाषा भवति। नियमेन विना विज्ञानः न केनापि विधिना भवितुं शक्यते। न्यूटनस्य गुरुत्वाकर्षण नियमः अस्ति, अतएव इदं विज्ञानं। पाणिनेः सर्वदा सर्वथा च उपयोगिता इदम् अस्ति यत् तेन भाषासु नियमाः सम्पादिताः सन्ति। नियमेन विना न कोऽपि शब्दः तेन अनुशासितो अस्ति। अयं नियमः प्रकृति प्रत्यय विधिना अनुशासितः। प्रकृति प्रत्यय विधि आवेदम ब्राह्मण ग्रंथम तस्मात् आवर्तमाना अस्ति केतपु पुनातु अथ च एवं अन्य अन्य अनेके मंत्राः सन्ति येन ज्ञायते यत् स विधिः पूर्वमपि आसीत्। निरुक्त शास्त्रे प्रोक्तम् अस्ति यत् शाकटायनेन सर्वेपि शब्दाः यौगिकाः प्रकृति प्रत्यय विधिना सम्पादयितुं शक्यन्ते इति तेन प्रोक्तम्। परन्तु तत्र तेन इदमपि प्रोक्तं यत् केचन वैयाकरणाः न सर्वे शब्दाः यौगिकाः, अपि तु केचन शब्दाः यद्यपि तत्र महान् राशिः अस्ति ते प्रकृति प्रत्यय विधिना सम्पाद्यन्ते। तस्मिन्नेव संग्रहे पाणिनिरपि अस्ति। पाणिनिना प्रोक्तं यद अधिकांश शब्दाः प्रकृति प्रत्यय विधिना निर्मीयन्ते, परन्तु केचन शब्दाः सन्ति रूढाः, ये प्रकृति प्रत्यय विधिना निष्पादयितुं न शक्यन्ते इति पाणिनिना प्रत्यपादि। अथ च अस्मिन् शताब्द्यां ब्लूमफील्ड महोदयेन ये शब्दाः वर्गीकृताः सन्ति तेषु रूपम् इति मॉर्फोलॉजी वा इति यत् प्रोक्तं तत् तेषु सर्वेष्वपि पाणिनेः उदाहरणं प्रोक्तमस्ति। पाणिनि उदाहरणेन विना रूप इत्यस्य व्याख्यानं न शक्यते कर्तुं। पाणिनि विधिनैव प्रकृति प्रत्यय विज्ञानेन रूपिम् अथवा मॉर्फीम् इत्यस्य विधानं कर्तुं शक्यते इति अस्माभिः प्रोच्यते। अद्यत्वे येऽपि शब्दाः अस्माभिः अधीयन्ते, प्रोच्यन्ते, पाठ्यन्ते, तेषु सन्ति केचन शब्दाः ये नवीन विधिना अपि अस्माभिः आलोचयितुं शक्यते। नवीन विधिरस्ति यत् तत्र प्रकृति प्रत्यय विज्ञानं संगतम् अस्ति वा न वा। केचन शब्दाः सन्ति, अङ्गुलिगणनीयाः शब्दाः सन्ति यत्र आलोचनं कर्तुं शक्यते यत् तत्र पाणिनेः अथवा उणादिसूत्रस्य अथवा यास्कस्य प्रकृति प्रत्यय विधि आहत्य समीकृता अस्ति वा न वा इति तत्र सम्पादितुं शक्यते। यथा अस्ति कुसुम शब्द इति। कुसुम शब्दः अयम् उणादिसूत्रेण कुस् धातोः उम प्रत्ययेन व्याख्यातः अस्ति, परन्तु कुस् धातु अस्ति कुसुम शब्दे वा न वा, उम प्रत्ययो अस्ति कुसुम शब्दे वा न वा इत्यत्र परीक्षणीयमस्ति। पाणिनिना प्रकृति प्रत्ययस्य निर्धारितं, तत्र प्रकृतेः प्रत्ययस्य का परिभाषा इति तेन न प्रोक्तं, परन्तु सूक्ष्मतया तेन इयं प्रकृति अयं प्रत्ययः इति निर्धारितमस्ति। महाभाष्येन सिद्धं तु अन्वय व्यतिरेकाभ्याम् इति सूत्रे
प्रकृति प्रत्ययोः परिभाषा निर्मिता अस्ति। अथ च आधुनिक भाषा विज्ञानेष्वपि मोर्फिम् इत्यस्य परिभाषा वर्तते। पतंजलि महोदयेन या परिभाषा अस्ति प्रकृति प्रत्ययस्य अथवा मोर्फिम् इत्येतस्य, सैव परिभाषा अन्य शब्दैः ब्लूमफील्ड महोदयेन अपि स्वीकृता अस्ति। परिभाषा अस्ति यत् प्रकृतिः वा धातुः वा प्रत्ययः वा तदेव शक्यते भवितुं यत् तस्य अन्य शब्देभ्यः तुलना विधातुं शक्यते, यथा ध्वनिरूपेण वा अर्थरूपेण च। यथा पचति पचतः पचन्ति इत्यत्र अस्मिन् शब्दे पच धातु पच अस्ति। पचति इत्यत्रापि पचतः इत्यत्रापि पचन्ति इत्यत्रापि पच इति ध्वनिः अस्ति। अथ च अर्थोऽपि अस्ति, तत्र अर्थोऽपि पकाना इत्यर्थः तत्र भवति। अतः पच इति मोर्फिम्। अति इति खण्डः सर्वत्र प्रभवति। एवं च अर्थोऽपि तत्र वर्तते तथा भूतः। अतएव अति इति प्रत्ययः। एवं तुलनया का अस्ति प्रकृतिः कः अस्ति प्रत्ययः इति तुलनया शक्यते विधातुं। परन्तु कुसुम शब्दे कुस् धातुरस्ति वा न वा, उम प्रत्ययो अस्ति वा न वा इत्यस्य परीक्षा भवतु। कुस् धातुः यस्मिन् अर्थे धातुपाठे वर्तते सः अर्थः कुसुम शब्दे नास्त्येव। कुस् धातु कस्मिन् अर्थे वर्तते? धातुपाठे वर्तते कुस् संश्लेषणे इति। तेन तद्भव भाषासु शब्दाः निर्मिताः, घुस्ना, घोंसला इत्येते शब्दाः निर्मिताः। तो कुस् धातु अर्थः संश्लेषणं। संश्लेषणं नाम तत्र घुस्ना इति क्रिया भवतु। परन्तु कुसुम शब्दे घुस्ना इति क्रिया वर्तते नैव वर्तते कदापि। अथ च उम प्रत्ययः अन्येषु शब्देषु तुलनया विधातुं शक्यते वा न वा? उम प्रत्ययः अन्येषु शब्देषु नास्त्येव। अतः कुस् धातुः वा स्यात् उम प्रत्ययः वा स्यात् अत्र सन्देहो भवति। परन्तु यदि आधुनिक भाषा विज्ञान पद्धतिः स्यात् तर्हि आधुनिक भाषा विज्ञान पद्धतौ ये कुसुम शब्दस्य यः समाजे स्वाभाविक रूपेण यः विकासो अस्ति सः विकासः तत्र प्रदीयते। सः विकासः अपि तु पूर्वं सामाजिक विकासः एव भवति, पश्चादेव शास्त्रेण अनुशिष्यते। शास्त्रेण अनुशासनं पश्चात् समाजे यः विधि सः पूर्वम्। एवं च कुसुम शब्दस्य शास्त्रात् पूर्वं समाजे का विधिरस्ति इत्यस्माभिः परीक्षणीयम्। कुसुम शब्दः मनस् शब्देन परीक्ष्यते। सर्वतः पूर्वं मनस् शब्दः आसीत्। मनस् शब्दात् सु इति पूर्वपदं प्रोक्तं। तेन शब्दः भवति सुमनस् इति। मनस् शब्दात् सु इति पूर्वपदेन शब्दो भवति सुमनस् इति। सुमनस् शब्दस्य पूर्वम् अर्थः अस्ति शोभनं मनः यस्य इति सुमनः इति भवति। वेदे मन्त्रो अस्ति जायाः पुत्राः सुमनसो भवन्तु। अत्र सुमनः शब्दस्य अर्थः शोभनः विचारः यस्य अस्ति स भवति सुमनः। एवं च वेदे अथर्ववेदे सुमनः शब्दस्य अर्थः शोभनः विचारः। पश्चात् तु अर्थविस्तार विधिना सुमनः शब्दः पुष्पार्थे समजायत। पुष्पार्थे जनमनः सुमनः सुरभिः श्रियम्। अत्र सुमनः शब्दस्य पुष्पार्थः। लिंगानुशासने भी प्रोक्तम् अप्सु मनः समासिकता वर्षाणां बहुत्वं च। तेन लिंगानुशासने सुमनः शब्दः नित्य स्त्रीलिंगे नित्य बहुवचने प्रोच्यते इति लिंगानुशासनेन ज्ञायते। एवं च सुमनः शब्दः अर्थविस्तारं प्राप। अर्थविस्तारं तत्र समजनि। पश्चात् तु सुमनः शब्दस्य द्वौ रूपौ भूतौ। एकतः सुमनः शब्दस्य सुम्न शब्दः, अपरश्च सुमन शब्दः। सुम्न शब्दः मध्यलोप विधिना, सुमन शब्दः अन्तलोप विधिना। सुम्न शब्दस्य प्रयोगः पाणिने अनुशासने क्रियते। देव सुम्नयोर् यजुषि काठके इति सुम्न शब्दः प्रोच्यते। सुमन शब्दोऽपि भृशादिषु भुव्यच्योर्लोपश्च हलः इति सूत्रे सुमनायते इति प्रोक्तं। तत्र स अन्तलोप भवति। एवं च सुमनायते इति भवति। एवं च सुम्न शब्दः सुमन शब्दश्च मध्यलोप विधिना अन्तलोप विधिना च द्वौ शब्दौ सम्भूतौ। पश्चात् तु सुमन शब्दात् न ध्वनिरपि निःसृता, तेन निःसृतः, तेन सुम शब्दः सम्भूतः।
सुम शब्द अयं भामिनी विलासे नीति सुमावली इत्यादि प्रयोगेषु प्रोच्यते। अनन्तरं सुम शब्दात् पूर्वं कु इति पूर्वपदे कुसुम शब्दः निरमीयत। कुसुम शब्दः, कुसुम शब्दः अयं इति रूपं एवं रूपं पाणिनि सूत्रेषु प्राप्यते। यथा सूत्रमस्ति कुमुद नटवेत्सेभ्यो मतु, अत्र कुमुद शब्दो अस्ति, एवं कु पूर्वपदः अस्ति एव। एवं सुम शब्दात् कुसुम शब्दः प्रादुर्भूतः इत्येवं यदि प्रोच्येत तर्हि कुसुम शब्दस्य स्वाभाविकः विकासः, समाजे यः विकासः समजने तत् अस्माभिः तत्र प्रोच्यते। एवं च कुसुम शब्दस्य अयं विकासः भवितुं शक्यते इति वयं वक्तुं पारयामः। अथ च अन्यः शब्दो अस्ति, अन्यः शब्दो अस्ति चन्द्रमस् इति। चन्द्रमस् इति शब्दः अस्ति। चन्द्रमस् इति शब्दस्य यास्केन निर्वचनं कृतं। यास्केन निर्वचनं चन्द्र प्लस मस् इत्येवं रूपेण। तत्र व्युत्पत्तिरस्ति, विग्रहो अस्ति चान्द्रं मानम् अस्य अथवा चन्द्रो माता इति यास्केन निर्वचनं कृतं। प्रथमः चान्द्रं मानम् अस्य, द्वितीयः चन्द्रो माता, एवं निर्वचनं कृतं। तस्य अर्थः चन्द्रः एव मासस्य निर्माता भवति, मासस्य निर्माता चन्द्रः भवति, चान्द्रमासो भवति। एवं च चान्द्रमासोऽयं चन्द्रेण निर्मीयते, अतएव सुष्ठु व्युत्पत्तिः कृता चन्द्रो माता इति। चन्द्रः मासस्य निर्माता भवति, एवं तस्य अर्थो भवति। व्युत्पत्तिरियं यास्कस्य शोभनेभ्यः शब्देभ्यः शोभनतरा, शोभनतरेभ्यः शब्देभ्यः शोभनतमा वर्तते इयं। यतो हि मा धातुरियं आधुनिकैः भाषाविज्ञानिकैः स्वीक्रियते यत् मा धातुः भारोपी युगिनो अस्ति। भारोपी इंडो यूरोपियन युगिनः मा धातुरस्ति। ऑक्सफोर्ड डिक्शनरी मध्ये प्रोक्तम्, ऑक्सफोर्ड डिक्शनरी मध्ये यत् मा धातुरस्ति, प्रोटोटाइप मास, तत्र प्रोटोटाइप इंग्लिश भाषायामपि लैटिन भाषायामपि प्राप्यते। ऑक्सफोर्ड डिक्शनरी मध्ये प्रोक्तमस्ति यत् यत् अत्र अस्ति मा धातुः, और मा धातुः अस्ति अस्य या परिभाषा अस्ति प्रकृति प्रत्ययस्य, सा परिभाषा अत्र संगृह्यते। यतोऽयं मा धातुः ध्वनि रूपेण प्राप्यते चंद्रमास इत्यत्र, अपि च इंग्लिश भाषायां मून इत्यत्र, मून MOON मून, मून इत्यत्र प्राप्यते। ऑक्सफोर्ड डिक्शनरी मध्ये प्रोक्तं यत् मून इति शब्दः मा धातु रूपेण निर्मितः, मा धातु रूपेण। अत्र ध्वनि साम्यं भवति, अथ च अर्थसाम्यमपि, अर्थसाम्यमपि। धातुपाठे प्रोक्तं यत् मा धातुः अस्ति मापने अर्थे, अथ च ऑक्सफोर्ड डिक्शनरी मध्ये प्रोक्तं यत् मा धातुरस्ति मेजरमेंट इत्यस्य अर्थे। डिक्शनरी मध्ये प्रोक्तं लैटिन मेतिरी, METIRI, लैटिन भाषायाम् अस्ति। अस्य अर्थः मेजर इति अस्ति, मेजर इति अर्थो अस्ति। एवं च यास्कीय धातु मा धातु मापने अर्थे, अथ च लैटिन भाषायां मेजरमेंट इत्यस्य अर्थे। एवं च अर्थरूपेण संगति भवति अत्र। एवं च ध्वनि रूपेणापि अत्र संगतिः, अर्थरूपेणापि संगतिः। एवं च निश्चप्रचम मा धातु अस्त्येव, मा प्रकृतिः अस्त्येव इति वयं शक्तुं पारयामः। एवं च मया प्रोक्तं यद् यास्कस्य निरुक्तिरियं शोभनेभ्यः शब्देभ्यः शोभनतरा वर्तते अत्र। पश्चात् मास इति शब्दः अपि शब्दोपि चन्द्रार्थे प्राप्यते। मास सकारान्तः इति शब्दः चन्द्रार्थे प्राप्यते। यतो हि अयमपि चन्द्रः परिमापकः भवत्येव, अतएव मास शब्दः चन्द्रार्थे प्राप्यते। वेदे प्रोक्तं सूर्ये ज्योतिरदधुः मासि अक्तून्, वेदे प्रोक्तं सूर्ये ज्योतिः अदधुः मासि अक्तून्। यत् सूर्ये ज्योतिः भवति, दिनं भवति, अथ च मासि चंद्रमसे अक्तु रात्रि भवति। एवं च लौकिक साहित्ये निशाकर शब्द चंद्रार्थे प्रोच्यते, यतो हि निशा चंद्रेण निर्मीयते इति। एवं च मासि अक्तून्, मास शब्दः चंद्रार्थे वेदे प्राप्यते। अथ च अनन्तरं मास इति शब्दः मास इत्यर्थेपि अस्ति। यथा दशमे मासि सूतवे, वेदे अस्ति दशमे मासि सूतवे, अत्र मासि इति शब्दः चंद्रार्थे वर्तते।
महीना इत्यस्य अर्थे वर्तते, 10वें महीने में। तो यहाँ पर अत्र मासी शब्द महीना इति अर्थे वर्तते। एवं मास शब्द पूर्वं चंद्रार्थे, पश्चात तु अर्थविस्तार विधिना मासः इत्यस्य अर्थे भवति। एकैव शब्दः विभिन्न विभिन्नार्थे वर्तते। पश्चात च मास इति अकारान्तः मास शब्दः निरमीयत सामाजिके समाजे। एवं च वेदे प्रोच्यते अरुणो मासकृत वृकः पथायन्तं ददर्शे हि। अरुणो मासकृत वृकः, मासकृत यस्य विग्रह द्वयं, मा सकृत इति मासकृत इत्यपि। तो मासकृत इत्यस्य अर्थः मासस्य कर्ता चंद्रः, वृकः इति चंद्रः इति यास्के निरुक्ते प्रोच्यते, वृकः इति चंद्रार्थे वर्तते। हाँ, एवं अत्र मासकृत वृकः मास शब्दः अस्मिन् अर्थे वर्तते। एवं च मास शब्दः सकारान्तः, तेन पूर्णमाः पूर्णमासी शब्दो निर्मितो अस्ति चंद्रार्थे, अथ च अकारान्तोऽपि अस्ति। एवं च शब्दोऽयं किंचित् परिवर्तनेन विभिन्नार्थे वर्तते। एवं च मास शब्दः सकारान्तः चंद्रार्थे, मास अकारान्तः महीना इत्यस्य अर्थे, अथ च समा शब्दः वर्षार्थे। तत्र वर्णविपर्ययः सम्भवति। वर्णविपर्ययेणापि किंचित् अर्थ परिवर्तनेन वर्णविपर्ययः क्रियते। यथा याग इत्यस्य गया इति, प्रयागः इत्यस्य गया, अत्र वर्णविपर्ययेण द्वौ अपि शब्दौ निर्मितौ भवतः। एवं च चंद्रमस शब्दः अत्र निरुक्तिः सर्वथा श्रेष्ठा भवति। अन्यः शब्दो अस्ति अप्सरस इति वा, अप्सरस शब्दः। अप्सरस शब्दस्य उत्पत्तिः निरुक्ते क्रियते अपसारण्यपि वा, अपसारण्यपि वा, जले सरति प्रसरति इति अपसारणी रूपेण स अप्सरस इति भवति। तत्र मत्स्यरूपा काचन देवी मत्स्यरूपेण तेन निभावितम्। एवं च मनोरवसर्पणं जलप्लावन कथायां प्राप्यते। मनोरवसर्पणं तत्र देवी मत्स्यरूपा आसीत्, सा तत्र प्राप्ता आसीत्। एवं च एषा व्युत्पत्तिः सर्वश्रेष्ठा अस्ति। अप्सर इति, अप्सरः, अप्सु सरति इति। परं निरुक्तकारेण परंपरा निरूपेण तस्य व्युत्पत्ति पश्चात् कृता। यत् अप्सरस् इति इत्यस्य व्युत्पत्ति अ प्लस सर इति, अथवा अप्स प्लस र इति, अप्स प्लस र अप्सर, अथ च अ प्लस सर इति अप्सर इत्येव व्युत्पत्ति कृता। अत्र एषा व्युत्पत्ति एतद् व्युत्पत्तिद्वयम् आलोचनीयं भवति। यतोहि अप्स र, अप्स शब्दस्य अर्थः तत्र कृतं रूपम् इति। कथं रूपं सम्भवति? तेन प्रोक्तं निरुक्त शास्त्रे यत् स इत्यस्य भक्षणम् इत्यस्य अर्थः, अप्स इति स इत्यस्य भक्षणम् अर्थः। अप्स इति यत् अनदनीयं भवति, यत् अभक्षणीयं भवति, तद् रूपवती भवति इति तेन प्रोक्तं। परन्तु तत्र सन्देहो भवति यत् किञ्चनापि वस्तु अभक्षणीयं अस्ति, तत् सर्वमपि रूपवान् भवति किम्? तत् सर्वं सुन्दरं भवति किम्? परन्तु तेन प्रोक्तम् इदं यत् अप्स इति शब्दस्य अयम् अर्थः। अथ च आप्सर इत्यस्यापि सर शब्दस्य रूपम् इत्यस्य अर्थे तेन व्युत्पत्तिः न कृता, परन्तु देवरज्जा महोदयेन कृता अप्सर इत्यस्य स्फुर धातोः अप्सर शब्दः निर्मितः, स्फुर धातोः। परन्तु स्फुर धातोः अप्सर शब्दस्य अत्र संगतिः नैव भवति, तत्र किं प्रतिजानीमः वयं? तत्र अत्र अस्ति अप्सर शब्दः एव पश्चात् काले लक्षणया रूपवान् इत्यर्थे सम्बभूव। रूपवान् इत्यर्थे अप्सर शब्दः सम्बभूव। रूपवान् इत्यस्य अतः च पश्चात् समाजे विचारितं यद् रूपवान् यदि अस्ति तत्र निषेधः किमर्थः? अतः तैः निषेधः निस्सारितः, इति निषेधः निस्सारितः इति तेन चिन्तितं यत् अत्र निषेधो भवितुं शक्यते। अतः निषेधः तेन निस्सारितः, सर इति रूपः सम्बभूव। अप्सर शब्दस्य एव फारसी भाषायां हूर इत्यस्य हूर इति शब्दः सम्बभूव। एतेन ज्ञायते यत् भारतेपि और ईरान देशेपि
अप्सर शब्दस्य अनिष्क्रान्तः अप्सर शब्दः आसीत्, एवं च अयं शब्दः समजनि इति वयं कर्तुं शक्नुमः। एवं च अन्य शब्दो अस्ति नभस् इति। नभस् इत्यस्य अर्थः निरुक्तकारणे प्रोक्तम् अपि वा भन एव स्यात् विपरीतः। भासनः भासनः सन् नभः, भासनः सन् नभः, भासन शब्दे स लुप्तः, तेन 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 निर्मितः भानः पश्चात् वर्णविपर्येण भवति नभः इति। एवं च अति विश्रामेण अति परिश्रमेण तेन निरुक्ति इदं प्रोक्तमस्ति। अपि च तेन तत्र उक्तं न भाति इति वा, न भाति, न भाति इति नहीं, न भाति, नेगेशन ऑफ नेगेशन, निषेधस्य निषेधः, तेन तेन ज्ञायते यत् भात्येव, न भाति इत्यस्य अर्थः भात्येव। तत् अत्र तु द्वौ नकारौ, अत्र द्वौ निषेधरूपो नकारौ तु नास्त्येव अत्र अस्तः। तत् कथं वयम् अत्र जानीमः यत् द्वौ निषेधवाचकौ शब्दौ अस्ति? मया पृच्छ्यते यत् एकनिषेधेनापि शक्यते कार्यं कर्तुम्। एकनिषेधेनापि यथा पाणिनिना शब्दोऽस्ति नभ्राट् इति। नभ्राट् इत्यस्य एकः निषेधवाचकः अर्थः। नभ्राट् शब्दस्य आकाश आसमान इत्यस्य अर्थः यत्र कालिमामयः आकाशः, क्षप कालिमामयः आकाशः इति नभ्राट् शब्देन प्रोच्यते। कालिमामयः आकाशः एव पूर्वं नभः शब्देन प्रोच्यते स्म। यथा कालिदासेन प्रोक्तं क्षपा तमस्काण्ड मलीमसं नभः, अत्र नभः शब्दः कालिमामयः मयं नभः शब्दः इति प्रवृत्ति। अच्छा माघिने धन्यवादः। तेन प्रोक्तमस्ति तत्र नभः शब्दोऽस्ति कालिमामयं नभः इत्यस्य। एवं नभ्राट् शब्दोऽपि नभः शब्दोऽपि पूर्वं कालिमामयं नभः शब्दं ब्रवीति स्म, पश्चात् तु समान रूपेण विभिन्न अर्थेपि तेन प्रोक्तम्। एवं च सन्ति अनेकेपि शब्दाः, यथा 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 अचतुर शब्दः। अचतुर शब्दस्य अर्थः, अचतुर शब्दस्य अर्थः, अचतुर शब्देन निर्मितः चतुर शब्दः। चतुर शब्दः उणादि सूत्रेण निर्मितः चत धातौ उरन् प्रत्ययः। अत्र चत धातौ संगतिः नास्ति एव, उरन् प्रत्ययस्य संगतिः नास्ति एव। चत धातु अस्ति अर्थः याचनम् अर्थः, रे रे चातक सावधान मनसा इत्यत्र चत धातु संगतिरस्ति, परन्तु चतुर शब्दे चत धातु संगत्यर्थे कथं वर्तताम्, संगतिः नास्ति एव। एवं च मया चिन्त्यते यत् परिभाष्यते यत् अत्र अचतुरः शब्दः आसीत्। अचतुरः शब्दः इति बुद्धिमत्तार्थे प्रयुज्यते स्म। यस्य अक्षु द्यूतक्रीडायां समर्थते स्म। स अचतुरः यः न भवति, अर्थात् अचतुरः बुद्धिमान्, स निर्बुद्धि, अचतुरः निर्बुद्धि, स अचतुरः निर्बुद्धि यः न भवति स अस्ति चतुरः। एवं चतुर शब्दस्य अर्थः सामाजिक रूपेण संगति रूपेण अत्र सम्पादितुं शक्यते इति वक्तुं वयं पारयामः। धन्यवादः।